इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी विश्व आर्थिक मंचस्य दावोसीय शिखर सम्मेलनं सम्बोधितवान्। उक्तवान् च भारते निवेशस्य अयं सर्वोत्तमः कालः अस्ति। संयुक्त अरब अमारातस्य अबुधाबी वायुस्थानके जाते ड्रोनाख्ये आक्रमणे भारतीयद्वयेन सह 3 जनाः निहताः। केन्द्रप्रशासनेन उक्तं यत् राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च साम्प्रतं यावत् 16,48,00,000 कोट्यधिक एकाब्ज संख्याकानि कोविडरोधी सूच्यौषधानि उपलब्धीकारितानि सन्ति। जम्मूकश्मीरे प्रशासनेन प्रधानमन्त्री जन आरोग्य योजनायाः अन्तर्गतं 70,000,000 लक्षाधिकानि व्यक्तिगत स्वास्थ्य प्रपत्राणि वितरितानि सन्ति। भाजपा इत्यस्य दलस्य वरिष्ठनेता प्रधानमन्त्री च नरेन्द्र मोदी अद्य आगामि निर्वाचनानाम् अन्तर्गतं स्वीयस्य संसदीय क्षेत्रस्य वाराणसी नगरस्य दलकार्यकर्तृभिः सह वार्तां कृतवान्। प्रियाः श्रोतारः, देशे कोरोना महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु। अनवधानतां नैव आचरन्तु। सहैव सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखनासिकावरकं धारयन्तु। दैहिकदूरतां पालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। यतोहि औषधमपि समवधानतापि। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी विश्व आर्थिक मंचस्य दावोसीय शिखर सम्मेलनं सम्बोधितवान्। उक्तवान् च भारते निवेशस्य अयं सर्वोत्तमः कालः अस्ति। प्रधानमन्त्री विश्वासं व्यक्तीकृतवान् यत् भारतदेशः आगामि काले समग्रस्य विश्वस्य आशाः आकांक्षा च पूरयिष्यति। दावोस विश्व आर्थिक मंचस्य शिखर सम्मेलनं आभासीय माध्यमेन सम्बोधयता मोदिना प्रोक्तं यत् भारतदेशः अपरिमित शक्त्या सह निरन्तरतया अग्रगामी अस्ति। सः उक्तवान् यत् देशः स्वतन्त्रतायाः 75तमं वर्षोपलक्ष्यं परिपालयति। भारतेन साम्प्रतं यावत् 6,100,कोटि कोविडरोधी सूच्यौषधानि जनेषु प्रयुक्तानि। एषा एका भिन्नतमा उपलब्धिः अस्ति। प्रधानमन्त्री उक्तवान् यत् कोरोना संकटे भारतेन 80,00,00,000 जनेभ्यः निःशुल्कतया खाद्यानि प्रापितानि। अनेन राष्ट्रिय क्षमतायाः उदाहरणं दृश्यते। देशे च परिष्काराः उत्तमदिशायां वरिवर्धन्ते। वैश्विकैः आर्थिक विशेषज्ञैरपि भारतस्य निर्णयानां प्रशंसा विहिता। प्रधानमन्त्री उक्तवान् यत् अद्य भारतदेशः विश्वस्य 3यतमः सर्वातिशायी औषधनिर्माता देशः अस्ति। संयुक्त अरब अमारातस्य अबुधाबी वायुस्थानके जाते ड्रोनाख्ये आक्रमणे भारतीयद्वयेन सह 3 जनाः निहताः। संयुक्त अरब अमाराते अबुधाबी राष्ट्रिय तैलोद्योगस्य भण्डारागाराणां निकटे मुसाफ इत्यस्मिन् क्षेत्रे जाते विस्फोटे जनत्रयाः निहताः, येषु 2 भारतीयौ आस्ताम्। यमन इत्यस्य हौसी विद्रोहिभिः ड्रोन इत्यनेन कृते आक्रमणे अबुधाबी वायुस्थानकमपि ज्वालाकुलितम्। अबुधाबी इत्यत्र भारतीय दूतावासः संयुक्त अरब अमीरात इत्यस्य अधिकारिभिः समं सम्पर्के अस्ति। आकाशवाण्या सह भाषमाणेन संयुक्त अरब अमारातस्थेन भारतीय दूत संजय सुधीरेण विस्फोटे 2 भारतीयोः मृत्योः पुष्टिः कृताः। सः उक्तवान् यत् मृतकयोः चिह्नाङ्कनं क्रियते, येन श्वौ परिजनान् यावत् सम्प्रापयेताम्। केन्द्रप्रशासनेन उक्तं यत् राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च साम्प्रतं यावत् 16,48,00,000 कोट्यधिक एकाब्ज संख्याकानि कोविडरोधी सूच्यौषधानि उपलब्धीकारितानि सन्ति। स्वास्थ्यमन्त्रालयेन उक्तं यत् सम्प्रत्यपि राज्यानां केन्द्रशासित प्रदेशानां च पार्श्वे सपाद 13 सूच्यौषधानि सन्ति। अवशिष्टानि टीकाकरण अभियानान्तर्गतं प्रशासनं देशे सूच्यौषध निर्मातृभ्यः 75% सूच्यौषधानि क्रीत्वा राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च निःशुल्कतया वितरति।
संस्कृतवार्तायाः संस्करणमिदं इदानीमाकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयं आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। जम्मूकश्मीर प्रशासनेन प्रधानमन्त्री जन आरोग्य योजनायाः अन्तर्गतं 70,000,000-330,00,000 व्यक्तिगत स्वास्थ्य प्रपत्राणि वितरितानि। अवधेयास्पदं वर्तते यत् जम्मूकश्मीर प्रशासनेन प्रधानमन्त्री जन आरोग्य योजनायाः अन्तर्गतं सम्प्रति यावत् 57,000,000-9,00,000 जनेभ्यः इदं स्वास्थ्य प्रपत्रं प्रदत्तम्। 20+2000तमे वर्षे अस्याः योजनायाः प्रारम्भः आसीत्। तत्पश्चात् पञ्जीकृतानां भूयोऽपि 6,000,000 रोगिणां 18,200 चिकित्सालयेषु उपचाराः अभवन्। निर्वाचन आयोगः पंजाबे विधानसभासनेभ्यः मतदान योजनाय दिनं परिवर्तितवान्। नूतन घोषणानुसारं तत्र मतदानानि फरवरी 20 दिनांके आयोजयिष्यन्ते। इतः पूर्वं फरवरी 14 दिनांकः मतदानाय नियतः आसीत्। अवधेयं वर्तते यत् फरवरी मासस्य 16 दिनांके देशे रविदास जयन्ती परिपाल्यते इति निध्याय राजनीतिकदलैः निर्वाचन आयोगः तत्र मतदानस्य तिथिम् अग्रेसारयितुम् अनुरोधः कृतः आसीत्। भाजपा इत्यस्य दलस्य वरिष्ठनेता प्रधानमन्त्री च नरेन्द्रमोदी अद्य आगामि निर्वाचनानाम् अन्तर्गतं स्वीयस्य संसदीय क्षेत्रस्य वाराणसी नगरस्य दल कार्यकर्तृभिः सह वार्तां कृतवान्। आभासीय माध्यमेन आयोजिता उत्तरप्रदेशे मतदानानां दिनांकानां घोषणा अनन्तरम् इयं प्रधानमन्त्रिणः दल कार्यकर्तृभिः सार्धं प्रथमा वार्ता आसीत्। नमो ऐप इत्यस्मिन् तन्त्रांशे आभासीय वार्तायाः मध्ये श्रीनरेन्द्रमोदी भाजपादलस्य कार्यकर्तृभिः समं वाराणस्यां प्रचल्यमानासु विभिन्न विकास परियोजनासु चर्चाम् अकरोत्। सहैव कार्यकर्तॄन् स्वीयं नगरं स्वच्छीकर्तुम् आग्रहः अपि कृतवान्। प्रधानमन्त्रिणा प्रोक्तं यत् ये जनाः नवीन काशी विश्वनाथधाम्नः दर्शनार्थम् आगच्छन्ति तान् जनान् दलस्य कार्यकर्तारः काशीनगरस्य अन्येषु प्रमुखस्थानेषु यथा कबीरचौराहा, संत रविदास देवालय इत्यादिषु स्थलेषु गन्तुम् अनुमोदनं कुर्वन्तु, यतोहि ते जनाः एतेषां स्थलानां विकासम् अवगन्तुं शक्नुवन्ति। रिजर्व बैंकेन उक्तं यत् ओमिक्रॉन इति नवप्रकारकस्य कोविडस्य संकटापन्नायां स्थितौ अपि देशस्य समग्राः आर्थिक गतिविधयः सुदृढाः सन्ति। रिजर्व बैंकेन स्वीये मासिक प्रसंस्करणे उक्तं यत् उपभोक्तृषु व्यवसायस्य विश्वासोन्नयनेन सह कोषीय ऋणेष्वपि परिष्कारः जायमानः अस्ति। आरबीआई इत्यमुना आपूर्ति पक्षस्य उल्लेखं कुर्वन् उक्तं यत् रबी इत्यस्य अन्नानां रोपणादिकं बुवाई विगतवर्षस्य तुलनायाम् अधिकम् अस्ति। निर्माणस्य, सेवायाश्च क्षेत्राणाम् अनेकासु श्रेणीषु अपि विस्ताराभिमुखीत्वम् अस्ति। अन्ते च मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्री नरेन्द्रमोदी विश्व आर्थिक मञ्चस्य दावोसिया शिखर सम्मेलनं सम्बोधितवान्। उक्तवान् च भारते निवेशस्य अयं सर्वोत्तमः कालः अस्ति। संयुक्त अरब अमारातस्य अबुधाबी वायुस्थानके जाते ड्रोनाख्ये आक्रमणे भारतीयद्वयेन सह 3 जनाः निहताः। केन्द्रप्रशासनेन उक्तं यत् राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च साम्प्रतं यावत् 16,58,कोट्यधिकाब्ज संख्याकानि कोविडरोधि सूच्यौषधानि उपलब्धीकारितानि सन्ति। जम्मूकश्मीर प्रशासनेन प्रधानमन्त्री जन आरोग्य योजनायाः अन्तर्गतं 70,000,000-330,00,000 व्यक्तिगत स्वास्थ्य प्रपत्राणि वितरितानि। भाजपा इत्यस्य दलस्य वरिष्ठनेता प्रधानमन्त्री च नरेन्द्रमोदी अद्य आगामि निर्वाचनानाम् अन्तर्गतं स्वीयस्य संसदीय क्षेत्रस्य वाराणसी नगरस्य दल कार्यकर्तृभिः सह वार्तां कृतवान्। इति वार्ताः।